ओम श्री दक्षिणामूर्तिरुवाच अन्नपूर्णा मनुं वक्षे विद्या प्रत्यंगमीश्वरी यस्य श्रवणमात्रेण अलक्ष्मीनाशमाप्नुयात्। प्रणवं पूर्वमुच्चार्य मायां श्रियमधोच्चरेत् कामं नः पदं प्रोक्तं पदं भगवतीत्यथा। माहेश्वरी पदं पश्चादन्नपूर्णेत्यधोच्चरेत् उत्तरे वह्निदयिता मन्त्र केशबुधीरितः। ऋषिब्रह्माश्च मन्त्रस्य गायत्री छन्दैरितम् अन्नपूर्णेश्वरी देवी देवता प्रोच्यते बुधैः। माया बीजं बीजमहुः लक्ष्मी शक्तिरितीरिता कीलकं मदनं प्राहुर्मायया न्याशमाचरेत्। रक्तां विचित्रवासनां नवचन्द्रजूटामन्न प्रदाननिरतां स्तनभारनम्राम् अन्नप्रदाननिरतां नवहेमवस्त्रामम्बां भजे कनकमौक्तिकमाल्यशो नृत्यन्नमिन्दिशकलाभरणं विलोक्य ह्यष्टां भजे भगवतीं भवदुःखहन्त्रीं। आदाय दक्षिणकरेण सुवर्णदर्पं दुग्धान्नपूर्णमितरेण च रत्नपात्रम्। एवं ध्यात्वा महादेवीं लक्षमेकं जपेन्मनुं दशांशमन्नं जुहुयान्मन्त्रसिद्धिर्भविष्यति। एवं सिद्ध्यस्य मन्त्रस्य प्रयोगाच्छृणु पार्वती लक्षमेकं जपेन्मन्त्रं सहस्रैकं हविर्पुमेत्। महतीं श्रियमाप्नोति कुबेरत्रयसन्निभां जप्वैकलक्षं मन्त्रज्ञो गुणेदन्नं दशांशकम्। तत्कुलेन समुदृश्य दक्षय्यं नात्र संशयः अन्नं सृष्ट्वा जपेन्मन्त्रं नित्यं वारचतुष्टयम्। अन्नराशिमवाप्नोति स्वमलव्यापिनीमपि सहस्रं प्रजपेत्यस्तु मन्त्रं मेतं नरोत्तमः। इह भोगान्यथा कामान् भुक्त्वान्ते मुक्तिमाप्नुयात्। कुलेन जायते तस्य दारिद्र्यं कलहावलिः। न कदाचिदवाप्नोति दारिद्र्यं परमेश्वरी पलाशपुष्पैर्हवनमयुतं यस्य माचरेत्। सलब्ध्वा महतीं कान्तिं वशीकुर्या जगत्त्रयं पयसा हवनं मुच्यो याचरति कालिकः। तद्गेहे पशुवृद्धिश्च गावश्च बहुदुग्धदाः एवं मन्त्रं जपेन्मर्त्यो न कदाचिल्लभेद्भयम्। असौख्यमश्रियं दुःखं संशयो नात्र विद्यते हविष्येण गुणेभ्यस्तु नियुतं मानवोत्तमः। सर्वान् कामान् अवाप्नोति
दुर्लभानप्य संशयः अन्नपूर्णा प्रियागो यमुक्तो भक्तेष्टदायकः किमन्यदिच्छसि श्रोतुं भूयो मे वद पार्वती किमन्यदिच्छसि श्रोतुं भूयो मे वद पार्वती भूयो मे वद पार्वती इति श्री महात्रिपुर सिद्धान्ते अन्नपूर्णा मंत्रस्तवम् संपूर्णम्। ॐ श्री दक्षिणामूर्तिरुवाच अन्नपूर्णा मनुं वक्षे विद्या प्रत्यंगमीश्वरी यस्य श्रवणमात्रेण अलक्ष्मीनाशमाप्नुयात् प्रणवं पूर्वमुच्चार्य मायां श्रियमधोच्चरेत् कामं नः पदं प्रोक्तं पदं भगवतीत्यथा माहेश्वरी पदं पश्चादन्नपूर्णेत्यदोच्चरेत् उत्तरे वह्निदयिता मन्त्र केशबुधीरितः ऋषिब्रह्मास्य मन्त्रस्य गायत्री छन्दैरितम् अन्नपूर्णेश्वरी देवी देवता प्रोच्यते बुधैः मायाबीजं बीजमहुः लक्ष्मीशक्तिरितीरिता कीलकं मदनं प्राकुर्मायया न्याशमाचरेत् रक्तां विचित्रवासनां नवचन्द्रजूटामन्नप्रदाननिरतां स्तनभारनम्राम् अन्नप्रदाननिरतां नवहेमवस्त्रामम्बां भजे कनकमौक्तिकमाल्यशोभा नृत्यन्नमिन्दिशकलाभरणं विलोक्य ह्यष्टां भजे भगवतीं भवदुःखहन्त्रीं आदाय दक्षिणकरेण सुवर्णदर्पं दुग्धान्नपूर्णमितरेण च रत्नपात्रम् एवं ध्यात्वा महादेवीं लक्षमेकं जपेन्मनुं दशांशमन्नं जुहुयान्मन्त्रसिद्धिर्भविष्यति एवं सिद्ध्यस्य मन्त्रस्य प्रयोगाच्छृणु पार्वती लक्षमेकं जपेन्मन्त्रं सहस्रैकं हविर्पुमेत् महतीं श्रियमाप्नोति कुबेरत्रयसन्निभां जप्त्वैकलक्षं मन्त्रज्ञो गुणेदन्नं दशांशकम् तत्कुलेन समुदृश्य दक्षय्यं नात्र संशयः अन्नं सृष्ट्वा जपेन्मन्त्रं नित्यं वारचतुष्टयम् अन्नराशिमवाप्नोति स्वमलव्यापिनीमपि सहस्रं प्रजपेत्यस्तु मन्त्रं मेतं नरोत्तमः इह भोगान्यथा कामान् भुक्त्वान्ते मुक्तिमाप्नुयात् कुलेन जायते तस्य दारिद्र्यं कलहावलिः न कदाचिदवाप्नोति दारिद्र्यं परमेश्वरी
पलाशपुष्पैर्हवनमयुतं यस्य माचरेत् स लब्ध्वा महतीं कान्तिं वशीकुर्या जगत्त्रयम् पयसा हवनं मुच्यो याचरति कालिकः तद्गेहे पशुवृद्धिश्च गावश्च बहुदुग्धदाः एवं मन्त्रं जपेन्मर्त्यो न कदाचि लभेद्भयम् असौख्यमश्रियं दुःखं संशयो नात्र विद्यते अविश्येन गुणेभ्यस्तु नियुक्तं मानवोत्तमः सर्वान् कामानवाप्नोति दुर्लभानप्यसंशयः अन्नपूर्णा प्रियागो यमुक्तो भक्तेष्टदायकः किमन्यदिच्छसि श्रोतुं भूयो मे वद पार्वती किमन्यदिच्छसि श्रोतुं भूयो मे वद पार्वती भूयो मे वद पार्वती इति श्री महात्रिपुर सिद्धान्ते अन्नपूर्णा मन्त्रस्तवम् सम्पूर्णम्।